अवधूत चिंतन श्री गुरुदेव दत्त, श्री स्वामी समर्थ, श्री स्वामी समर्थ। स्वामी भक्तांनो, श्री गुरुदेव दत्तांचा हा प्रभावशाली मंत्र आजवर कित्येक भक्तांच्या जीवनातील संकटे आपोआप दूर करतो आहे। हा मंत्र ज्या ठिकाणी ऐकला जातो तिथं एक विलक्षण शांती पसरते, मन स्थिर होतं, आत्मा शांत होतो। जर तुमचं मन वारंवार भय, चिंता आणि अस्वस्थतेने भरलेलं असेल तर फक्त डोळे मिटा आणि हा मंत्र ऐकत राहा। या मंत्राच्या प्रत्येक अक्षरात एक दिव्य शक्ती आहे जी तुमचं रक्षण करते, मनोबल वाढवते आणि अंधारात अडकलेल्या वाटांमध्ये नवा प्रकाश दाखवते। हा मंत्र म्हणजे स्वयं दत्तगुरूच्या कृपाशक्तीचा प्रकट स्वरूप आहे। जेव्हा तुम्ही तो ऐकाल तेव्हा तुम्हाला जाणवेल की गुरूंचे आशीर्वाद अगदी तुमच्या सोबत उभे आहेत, शुद्ध, निर्मळ आणि प्रेमळ। या मंत्राच्या नादामध्ये असा चमत्कार दडलेला आहे की ऐकताच मन प्रसन्न होतं, विचार शुद्ध होतात आणि आयुष्याला नवीन दिशा मिळते। जिथे हा मंत्र आहे तिथे अंधार टिकत नाही। तो मंत्र म्हणजे जीवनात प्रकाश पसरवणारा दिव्य दीप आहे। प्रिय भक्तांनो, ज्या भक्तांनी श्रद्धेने आणि एकाग्रतेने या मंत्राचे श्रवण केले आहे त्यांनी स्वतः आपल्या आयुष्यात या मंत्राचा चमत्कार अनुभवला आहे। अनेकांची अडकलेली कामे मार्गी लागली आहेत, निराश मनात नवीन ऊर्जा, नवा विश्वास जागवला गेला आहे। म्हणूनच मी तुम्हाला सांगतो, दररोज सकाळी फक्त 15 मिनिटे शांत बसून श्रद्धेने हा मंत्र ऐका। हा मंत्र तुमच्या घरामध्ये ऐकवताना त्यातून निर्माण होणारी दिव्य ऊर्जा तुमचं घरही पवित्र करेल आणि तुमचं मनही प्रसन्न करेल। श्री दत्तगुरूंचा आशीर्वाद हा केवळ शब्दामधून मिळत नाही, तो मनाच्या खोल अंतरात बिंबवावा लागतो, श्रद्धेच्या नेमस्त नादात सामावून जावा लागतो आणि मग हळूहळू तुमच्या जीवनात चमत्कार घडू लागतात। नवी दिशा, नवे मार्ग आणि नवे यश तुमच्या पावलाशी येऊन मिळतात। हा मंत्र म्हणजे गुरुकृपेचं गुपितद्वार आहे। त्याला उघडण्याची गुरुकिल्ली म्हणजे श्रद्धा आणि नियमित श्रवण। कधी तुम्हाला असं वाटलंय का, काम होतानाच थांबतात, इच्छा पुन्हा पुन्हा अपूर्णच राहतात आणि कोणतंही काम करताना मन लागत नाही, चारीही बाजूनी अंधारच दिसतो, एकही आशेचा किरण सापडत नाही। जर या सगळ्या गोष्टी तुमच्या आयुष्यात घडत असतील तर आज आम्ही तुमच्यासोबत एक मंत्र शेअर करत आहोत, दत्तगुरूंचा मंत्र, जो या अडथळ्यातून मार्ग दाखवतो। हा मंत्र तुम्ही रोज श्रद्धेने ऐका, सतत जप केला, मनापासून श्रवण केलं तर तुम्हालाच याचा चमत्कार वाटू लागेल। पण लक्षात ठेवा, केवळ ऐकून काहीच घडत नाही। मनामध्ये विश्वास हवा, देवावरती निष्ठा हवी, भक्ती हवी। जर अभक्तीने, शंकेने तुम्ही ऐकत असाल तर हा मंत्र तुम्हाला अनुभव देणार नाही। कारण जिथे दत्तगुरूचं नाव घेतलं जातं तिथे संकटं मागे हटतात, शत्रू थांबतात आणि प्रारब्ध देखील बदलतं। हा मंत्र म्हणजे केवळ ध्वनी नव्हे, तर तो दत्तगुरूंची कृपा आहे। आणि तुमची जर श्रद्धा असेल तर आज, अगदी आजपासून हा मंत्र संपूर्ण ऐका, अनुभव घ्या आणि बदला स्वतःचं नशीब। प्रिय भक्तांनो, हिंदू पुराणामध्ये या मंत्राला एक अत्यंत प्रभावी आणि दिव्य स्थान दिलं गेलं आहे आणि म्हणूनच आज आम्ही हा मंत्र विशेषतः तुमच्यासाठी घेऊन आलो आहोत। या मंत्रातून निघणारे प्रत्येक शब्द तुमच्या मनामध्ये सकारात्मक ऊर्जा भरतील, आत्मविश्वास जागवतील आणि एक विलक्षण शांती निर्माण करतील। हा मंत्र जप करत गेलात तर तुमचं अस्थिर झालेलं मन हळूहळू शांत होईल, आयुष्यातील अनेक अडचणी आपोआप कमी होऊ लागतील। आता वेळ आहे श्रद्धेने स्वीकारण्याची, या दिव्य मंत्राचा आवाज मनापासून ऐकण्याची। चला तर भक्तांनो, या मंत्राचा चमत्कारी नाद आपल्या जीवनात गुंजवूया। ॐ नमो गुरुदत्तात्रय धनप्रदाय नमः। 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 ॐ नमो गुरुदत्तात्रय धनप्रदाय नमः।